विश्वेश्वरी निखिल सिंहासना त्रिनयना भुजगोपवीता शङ्खाम्बुजा स्यामृतकुम्भकपञ्चशाखा राज्ञी सदा भगवती भवतु प्रसन्ना जन्माटविप्रदहने दववह्निभूता तत्पदपङ्कजरजोगतचेतसाम्या श्रेयोवतां सुकृतीनां भवपाशभेत्री राज्ञी सदा भगवती भवतु प्रसन्ना देव्याययादनुजराक्षसदुष्टचेतो यग्भावितं चरणनुपुरसिञ्जितेन इन्द्रादिदेवहृदयं प्रविकासयन्ति राज्ञी सदा भगवती भवतु प्रसन्ना धुक्कार्णवेहि पतितं शरणागतं या चोद्धत्यसा नयति परं दयाब्धिः विष्णुर्गजेन्द्रमिव भीतभयापहर्त्री राज्ञी सदा भगवती भवतु प्रसन्ना यस्या विचित्रमखिलं हि जगत्प्रपञ्चम् कुक्षौ विलीनमपि सृष्टिविसृष्टिरूपात् आविर्भवत्यविरतं चिदचित्स्वभावं राज्ञी सदा भगवती भवतु प्रसन्ना यत्पदपङ्कजरजः कणजप्रसादाद् योगीश्वरैर्विगतकल्मशमानसैस्तत् प्राप्तं पदं जनिविनाशहरं परं सा राज्ञी सदा भगवती भवतु प्रसन्ना यत्पदपङ्कजरजांसि मनोमलानि सम्मार्जयन्ति शिवविष्णुविरिञ्चिदेवैः मृग्यान्यापश्चिमतनो प्रणुतानि माता राज्ञी सदा भगवती भवतु प्रसन्ना यद्दर्शनामृतनदीमहदोगयुक्ता सम्प्लावयत्यखिलभेदगुह्यस्वनं ता तृष्णाहरा सुकृतिनां भवतापहर्त्री राज्ञी सदा भगवती भवतु प्रसन्ना यत् पदचिन्तन दिवाकरश्मिमाला चान्तर्बहिष्करणवर्कसरोजशण्डम् ज्ञानोदये सति विकास्य तमोपहर्त्री राज्ञी सदा भगवती भवतु प्रसन्ना हंसस्थिता सकलक्षिप्तमयी भवानी वाग्वादिनी हृदयपुष्करचारिणीया हंसी वहंसरजनीश्वरवह्नि नेत्रा राज्ञी सदा भगवती भवतु प्रसन्ना या सोमसूर्यवपुषा सततं सरं ते मूलाश्रया तडिदिवा दिवाविधिरं मध्यस्थिता सकलनाडिसमूहपूर्णा राज्ञी सदा भगवती भवतु प्रसन्ना चैतन्यपूरितसमस्तजगद्विचित्रा मातृप्रमेयपरिमाणतया च कास्ति या पूर्णवृत्यहमिति स्वपदाधिरूढा राज्ञी सदा भगवती भवतु प्रसन्ना या क्रमक्रमतया प्रविभाति नित्या स्वातन्त्र्यशक्तिरमलागतभेदभावा स्वात्मा स्वरूपसुविमर्स सुगम्या राज्ञी सदा भगवती भवतु प्रसन्ना याकृत्य पञ्चकनिबालनलालसैष्ट्यैस् सन्दृश्यते निखिल वेद्य शाश्वत आन्तर्दुता विशन्ति राज्ञी सदा भगवती भवतु प्रसन्ना यानुत्तरात्मनि पदे परमामृताप्तो स्वातन्त्र्यशक्तिलहरीव बहिःसरं ते संलीयते स्वरसतस्वपदे सभावा राज्ञी सदा भगवती भवतु प्रसन्ना मेरो सदैव हि दरीषु गायन्ति या भगवतीं परिवादिनीभिः विद्याधरा हि पुलकाङ्कितविग्रहा सा सदा भगवती भवतु प्रसन्ना राज्ञी सदा भगवती मनसा स्मरामि राज्ञी सदा भगवती वचसा गृणामि राज्ञी सदा भगवती शिरसा नमामि राज्ञी सदा भगवती शरणं प्रपद्ये राज्ञास् పఠేద్ భక్తి మానర నిత్యం దేవ్య ప్రసాద శివ విద్యాధర విరచిత శ్రీరాగ్ని స్తోత్రం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీమాత్రే నమ అని కామెంట్ చేయండి